जय श्री कृष्ण परमात्मा की जय। सद्गुरुनाथ महाराज की जय। श्री सद्गुरु पादुकास्तवम शंकराचार्य विरचितं। श्री समञ्चितमव्ययं परमप्रकाशमगोचरं भेदवज्रितमप्रमेयमनन्तमाद्यमकल्मषम् निर्मलं निगमान्तमद्वयमप्रतर्क्यमबोधकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। नादबिन्दुकलात्मकं दशनादभेदविनोदकं मन्त्रराजविराजितं निजमण्डलान्तर्भाषितम् पञ्चवर्णमखण्डमद्भुतमादिकारणमच्युतं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। व्योमवद्बहिरन्तरस्थितमक्षरं निखिलात्मकं केवलं परिशुद्धमेकमजन्म हि प्रतिरूपकम् ब्रह्मतत्त्वविनिश्चयं निरतानुमोक्षसुबोधकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। बुद्धिरूपमबुद्धिकं त्रितैककूटनिवासिनं निश्चलं निरतप्रकाशकनिर्मलं निजमूलकम् पश्चिमान्तरखेलनं निजशुद्धसंयमिगोचरं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। हृद्गतं विमलं मनोज्ञैभासितं परमाणुकं नीलमध्यसुनीलसन्निभमादिबिन्दुनिजांशुकम् सूक्ष्मकर्णिकमध्यमस्थितविद्युदादिविभाषितं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। पञ्चपञ्चऋषिकदेहमनश्चतुष्कपरस्परं पञ्चभूतसकामषट्कसमीरशब्दमुखेतरम् पञ्चकोशगुणत्रयादिसमस्तधर्मविलक्षणं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। पञ्चमुद्रसुलक्षदर्शनभावमात्रनिरूपणं विद्युदादिदगद्धगित्वरुचिर्विनोदयिवर्धनम् सिन्मुखान्तरवर्तिनं विलसद्विलासममायकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। पञ्चवर्णशुचिर्विचित्रविशुद्धतत्त्वविचारणं चन्द्रसूर्यसितग्निमण्डलमण्डितं घनसिन्मयम् शीत्कलापरिपूर्णमन्तरचिच्चमादिनिरीक्षणं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। हंसचारमखण्डनादमनेकवर्णमरूपकं शब्दजालमयं चराचरजन्तुदेहनिवासिनम् चक्रराजमनाहत्वोद्भवमेकवर्णमतः परं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। जन्मकर्मविनीलकारणहेतुभूतमभूतकं जन्मकर्मनिवारकं रुचिपूरकं भवतारकम् नामरूपैवर्जितं निजनायकं शुभदायकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। जन्मकर्मविनीलकारणहेतुभूतमभूतकं जन्मकर्मनिवारकं रुचिपूरकं भवतारकं नामरूपविवर्जितं निजनायकं शुभदायकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। तत्त्वकाञ्चनदीप्यमानमहानुमात्रमरूपकं सेन्द्रिकान्तरतारकैरवमुज्ज्वलं परमास्पदम्। नीलनीरदमध्यमस्थितविद्युदादिविभाषितं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। स्थूलसूक्ष्मसकारणान्तरखेलनं परिपालनं विश्वतैजजप्राज्ञचेतसमान्तरात्मनिजां सुखं सर्वकारणमीश्वरं निटलान्तरालविहारकं प्रातरेव हि मानसान्तरिभावयेद्गुरुपादुकाम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं।